संस्कृतछन्दोविमर्शः। मित्राणि नमो नमः। अहं डॉक्टर विक्रमजीतः, संस्कृते सहाचार्यः, राजकीयडूंगरस्नातकोत्तरमहाविद्यालयः बीकानेरम् इत्यत्र। अद्य अस्मिन् सत्रे संस्कृतछन्दोविमर्शः इति विषयमधिकृत्य संस्कृतछन्दसां विषये किञ्चित् सामान्यं विमर्शमहमत्र प्रस्तौमि। अथ छन्दः शब्दस्य को अर्थः? शब्दोऽयं स्वेच्छाचार इत्यस्यार्थे बहुधा प्रयुज्यते। यथा खलु स्वच्छन्दः, छन्दसा कृतम् इत्यादीन्यत्रोदाहरणानि वयं पश्यामः। प्राचीने तु वाङ्मये छन्दःशब्दोऽयं वेदस्यार्थे प्रयुज्यते। वेदमन्त्राणां बाहुल्येन छन्दोबद्धत्वादेव कालान्तरे वेदापरपर्यायत्वेन छन्दःशब्दः प्रयुक्तः। बहुलं छन्दसि, प्रणवश्छन्दसामिव, छन्दोभ्यः समारित्य समारित्य समाम्नाताः इत्यादीन्यत्रोदाहरणानि सन्ति। वेदस्यानुकरणादेव छन्दःशब्दस्य भाषायामपि प्रयोगः प्रारब्धः। अत्रेदानीं शब्दोऽयं गद्येतरपद्यरचनायाः कृते प्रयुक्तो दृश्यते। यथा गायत्री छन्दसामहं, ऋक्छन्दसा आशास्ते। इदं छन्दः वेदावरणकारित्वाद् छन्द उच्यते, छन्दांसि छादनादिति। विविधान् वर्ण्यविषयान् स्वात्मनि धत्ते इत्यस्माद्धेतुः छन्दयति संवृणोति भावानिति छन्दः इतीयं व्युत्पत्तिः कर्तुं शक्यते। अथवा पठितो श्रुतो वा छन्दः पाठकं श्रोतारं वा आह्लादयति इत्यस्माद् छन्दयति आह्लादयति इति छन्दः इत्यपि व्युत्पत्तिर्भवितुमर्हति। अक्षरसंख्या, अक्षरक्रमः, मात्रागणनं, यतिः, गतिश्च इत्येवमादिभिः सम्बद्धैः नियमैः व्यवस्थितं वाक्यं वाक्योच्चयो वा छन्दः कथ्यते। श्लोकशब्दस्य प्रयोगः पुरा अनुष्टुप् छन्दसः कृते भवति स्म। यथा श्लोके षष्ठं गुरुर्ज्ञेयम् इत्यादिस्थलेषु श्लोकशब्दः अनुष्टुबर्थवाचक एव। परमद्यत्वे तु व्यवहारे संस्कृतस्य छन्दसामान्यस्य कृते श्लोकशब्दस्य प्रयोगो भवति। पद्यशब्दस्यापि सैव स्थितिः। इदं छन्दः आङ्ग्लभाषायां मीटर् इति, उर्दू पारसीकभाषायाञ्च रुकन् इति, तद्बहुत्वे अराकान् इति अभिधीयते। विश्वस्य अन्यास्वपि भाषासु छन्दसां व्यवस्था विद्यते। हिन्द्यामपि विपुलं छन्दोबद्धं साहित्यमस्ति। यद्यपि कालान्तरे छन्दोनुशासनं नाम किमपि बन्धनमिति मन्यमानैः कैश्चित् खुलगये छन्दके बन्ध प्रासके रजतपाश अब गीतमुक्त औ युगवाणी बहती आयास इति लिखद्भिः मुक्तच्छन्द इत्याख्यं छन्दो मुक्तं वा इति काव्यं प्रवर्तितम्। अद्यत्वे हिन्दीभाषायाम् आधुनिकैः प्रायशः तादृशमेव लेलिख्यते। लौकिककाव्येषु तावत् पद्येष्वेव छन्दसो योजना मन्यते। गद्यं तु छन्दोहीनरचनारूपेण सर्वस्वीकृतः भवति। परं वैदिकच्छन्दसो विषये धारणा इयममान्या अस्ति। प्राचीनार्यपरम्परानुसारेण गद्यमपि छन्दोबद्धरचना एव मन्यते। दुर्गाचार्येण निरुक्तस्य स्ववृत्त्यां कस्यापि ब्राह्मणस्य वाक्यं समुद्धृतं, यस्य आशयोऽस्ति छन्दो विना वाणी समुच्चरिता न भवति, नाच्छन्दसि वागुच्चरति इति। भरतमुनिनापि छन्दोविरहितः शब्दः नैव स्वीक्रियते। छन्दोहीनो न शब्दोऽस्ति, न छन्दः शब्दवर्जितं, तस्मात्तूभयसंयोगो नाट्यस्योद्योगकः स्मृतः। कात्यायनमुनेः नाम्ना प्रख्यातं ऋग्यजुः परिशिष्टं पूर्वोक्तं तथ्यं स्वीकरोति। छन्दोभूतमिदं सर्वं वाङ्मयं स्याद्विजानतः, नाच्छन्दसि
न चापृष्टे शब्दश्चरति कश्चन। एवं खलु छन्दसः व्याप्तिः सम्पूर्णेऽपि वाङ्मये अस्ति। किं पुनः वाङ्मयं समस्तमिदं विश्वमेव छन्दसां रूपमस्ति। वस्तुतः गतेरेव नाम छन्दः विद्यते। इदमेव वेदस्य वास्तवं रूपमस्ति। छन्दः पादौ तु वेदस्य इत्यनेन सिद्ध्यति यच्छन्दःशास्त्रं वेदस्य प्रधानभूतमङ्गम्। यमाता राजभानसलगम् इत्येतत् किमपि लघुसूत्रं समग्रमपि वाङ्मयं व्याप्नोति। एतच्च सूत्रं वर्ड्स् ओल्डेस्ट कॉम्बिनेटोरिक फॉर्मुला इत्यपि वक्तुं शक्यते। छन्दःशास्त्रस्य प्राक्तनम् अभिधानमस्ति छन्दो विचितिः। अस्यैव छन्दो विवृतिः, छन्दोनुशासनं, छन्दोमानम् इत्यादीन्यपि नामान्युपलभ्यन्ते। तदिदं छन्दःशास्त्रं वैदिकलौकिकभेदेन द्विधा विभक्तम्। वैदिकछन्दांसि। वैदिकानि छन्दांसि अनेकभेदोपभेदवन्ति सन्ति। वैदिकछन्दसां मुख्यभेदानां विषये मतैक्यं नास्ति। किंच समस्तानां वैदिकछन्दसां संख्या 26 मन्यते। वेदे गायत्री, उष्णिक, अनुष्टुप्, व्रिहति, पंक्तिः, त्रिष्टुप्, जगति इत्येतानि सप्तछन्दांसि प्रायशः प्रयुक्तानि। वैदिकछन्दसां विशिष्टता इयं यत्तानि अक्षरगणनायां भवन्ति नियतानि। न तत्राक्षराणां गुरुलघुक्रमस्य कश्चिन्नियमविशेषः। उक्तञ्च कात्यायनेन यदक्षरपरिमाणं तच्छन्दः। किंच लौकिकसंस्कृतस्य छन्दस्सु एतद्नास्ति। तत्र तु वृत्तस्य अक्षराणां गुरुता लघुता निश्चितैव अस्ति। वेदः खलु निसर्गसिद्धा वाग्वर्तते, अतस्तत्र लौकिकछन्दोवत् गुरुलघुनियमो न वर्तते। लौकिकछन्दस्सु 4 चरणाः भवन्ति, किन्तु वैदिकछन्दस्सु नियमोऽयं न भवति। विना छन्दोज्ञानं यो वेदाध्ययन यजन याजनादिकानि कार्याणि करोति तस्य तानि सर्वाणि कार्याणि न भवन्ति फलदायकानि, पुनश्च स वै पापीयान् भवति इति स्पष्टमुक्तं कात्यायनेन। शताब्द्यनन्तरं लौकिकछन्दसां विकासः पूर्वोक्तेभ्यो वैदिकछन्देभ्यो जातः। लौकिकछन्दांसि। वाल्मीकिरामायणादारभ्य वेदादन्यत्र लोकेऽपि छन्दसां प्रवृत्तिः बभूव। उत्तररामचरिते भवभूतेरिदं वचः अहो नूतनश्छन्दसामवतारः इति। वाल्मीकिरामायणस्य चेयमुक्तिः शोकः श्लोकत्वमागतः इति लौकिकछन्दसां सूत्रपातमेव सूचयति। वाल्मीकिरामायणे 13 छन्दसां, महाभारते 18 छन्दसां, श्रीमद्भागवते च 25 छन्दसां प्रयोगो विहितः। छन्दशास्त्रे अनेकेषां छन्दसाम् उल्लेखः प्राप्यते। वस्तुतः लौकिकानां छन्दसां विस्तारो अनन्तः। अनुदिनं श्रूयमाणस्य लयान्वितस्य वाक्यस्य छन्दसः नामकरणमपि न शक्यम्। छन्दशास्त्रस्य परम्परा। भारतवर्षे प्राचीनकालादेव छन्दशास्त्रस्य स्थितिरस्ति इति नात्र संशीतिलेशः। किन्तु प्रामाणिकस्येतिवृत्तस्य अभावात् छन्दशास्त्रस्य परम्पराविषये इदमित्थमिति वक्तुं न शक्यते। कतिपयाचार्याणां मतानुसारम् अस्य शास्त्रस्य आदिगुरुः सर्वलोकशङ्करः भगवान् शङ्करः आसीत्। ततः परम्पराक्रमेण शास्त्रमिदं महर्षिः पिङ्गलो जग्राह। तद्यथा छन्दोज्ञानमिदं भवाद्भगवतो लेभे सुराणां गुरुः तस्माद्दुश्च्यवनस्ततोऽसुरगुरुर्माण्डव्यनामा ततः माण्डव्यादपि सैतवस्ततऋषिर्यास्कस्ततः पिङ्गलः तस्येदं यशसा गुरोर्भुवि धृतं प्राप्यस्मदाद्यहि क्रमात्। आचार्य पिङ्गलच्छन्दः सूत्रम्।
छन्दःशास्त्रविषयकेषु ग्रन्थेषु पिङ्गलस्य छन्दःसूत्रमेव प्राचीनतमो ग्रन्थः इति वयं जानीमः। अत एव छन्दःशास्त्रस्यापरं नाम पिङ्गलशास्त्रम् इत्यप्यस्ति। पिङ्गलस्य देशकालादिविषये निश्चयेन किमपि वक्तुं न शक्यते। श्रीपिङ्गलः आचार्यपाणिनेरनुज आसीदित्यनुश्रुतिरस्ति। पाणिनिसूत्राणामष्टाध्यायीव पिङ्गलस्य छन्दःसूत्राणामप्यष्टाध्यायी विद्यते। अष्टाध्यायेषु विभक्तः ग्रन्थोऽयं सूत्ररूपे अस्ति। आदितश्चतुर्थाध्यायस्य सप्तमसूत्रपर्यन्तं वैदिकच्छन्दसां लक्षणं प्रदत्तमस्ति। तदनन्तरं लौकिकच्छन्दसां वर्णनमस्ति। पिङ्गलः पाणिन्यनुजः स्वीक्रियते चेत् तस्य निवासः शालातुरम् इत्युक्ते लाहोर् इति। कालश्च प्रायशः 700 BC बिफोर् क्राइस्ट इति स्यात्। आचार्यबलदेवोपाध्यायानुसारमेषः महाराष्ट्रदेशस्य समुद्रतटवास्तव्यः आसीत्। एतन्मतं पुष्णाति पञ्चतन्त्रगतेयं श्लोकपङ्क्तिरपि। छन्दोज्ञाननिधिं जघानमकरो वेलातटे पिङ्गलम्। पश्चाद्वर्तिनां छन्दोग्रन्थानाम् आधारः आचार्यपिङ्गलस्य छन्दःसूत्रमेवास्ति। अस्य ग्रन्थस्योपलब्धासु टीकासु भट्टहलायुधकृता मृतसञ्जीवनी नाम्नी टीका अतिप्रसिद्धास्ति। यादवप्रकाशः भास्कररायश्चापि पिङ्गलस्य प्रामाणिकौ वृत्तिकारौ स्तः। इदानीं छन्दोविषयकाः केचन अन्येपि संस्कृतग्रन्थाः तेषां नामग्रहणं करोमि। जानाश्रयी छन्दोविचितिः। जनाश्रयोपाधिधारी आन्ध्रप्रदेशस्थः कश्चन नृपः 600तमे ईस्वीये ग्रन्थमेनं चकार। जयदेवच्छन्दः। पिङ्गलसूत्रानुसारी अष्टाध्यायात्मकः एष ग्रन्थः 900तमे ईस्वीये जयदेवेन रचितः। अस्मिन्नेव ग्रन्थे तत्तच्छन्दसां लक्षणानीदं प्रथमतया तेषु तेष्वेव छन्दस्सु निबद्धानि इति विशेषः। छन्दोनुशासनं। कर्णाटकस्य जैनविद्वान् जयकीर्तिः लौकिकच्छन्दांसि 1000तमे ख्रीस्ताब्दे ग्रन्थमिमं रचितवान्। वृत्तरत्नाकरः। केदारभट्टस्य प्रौढग्रन्थोऽयम्। अस्य बह्व्यः टीकाः एवास्य लोकप्रियतां महिमानञ्च ख्यापयन्ति। सुवृत्ततिलकम्। क्षेमेन्द्रेण 100अधिकैकसहस्रतमे ख्रीस्ताब्दे कृते अस्मिन् ग्रन्थे किं छन्दः कथं कदा कुत्र प्रयोक्तव्यं केन च महाकविना किं छन्दः सुप्रयुक्तम् इत्यादयः विषयाः साधु निरूपिताः सन्ति। क्षेमेन्द्रो मनुते यद्दरिद्रास्ते सन्ति कवयो ये हि स्वकाव्येषु अल्पानामेव छन्दसां प्रयोगं कुर्वन्ति। हैमछन्दोनुशासनं। कलिकालसर्वज्ञ इत्युपाधिधारिणा हैमशब्दानुशासनकारेण ख्यातेन वैयाकरणेन हेमचन्द्रेण 200 ईस्वीये रचिते अस्मिन् ग्रन्थे 8 संस्कृतप्राकृतापभ्रंशभाषाछन्दोविवेचनमुपलभ्यते। छन्दोमञ्जरी। उत्कलवासिना गङ्गादासेन 500 ईस्वीये कृतोऽयं ग्रन्थोऽपि अत्यन्तं लोकप्रियो वर्तते। वृत्तमौक्तिकं। भट्टशेखरेण 700 ईस्वीये रचिते अस्मिन् ग्रन्थे सवय्या प्रभृति हिंदी छन्दसामपि समावेशोऽस्ति। वृत्तमुक्तावली। 800 ईस्वीये रचिते अस्मिन् जयपुरनिवासिनो देवर्षि कृष्णभट्टस्य ग्रन्थे वैदिकच्छन्दसामपि सन्निवेशो विद्यते। श्रुतबोधः। कालिदासस्य नाम्ना ख्यातोऽयं ग्रन्थः
लौकिकच्छन्दसां परिचायकः श्लोके षष्ठं गुरुर्ज्ञेयम् इत्यादिरूपमनुष्टुब्लक्षणम् अस्मिन्नेव ग्रन्थे मिलति। अन्येपि बहवो वैदिकलौकिकछन्दो ग्रन्थाः उपलभ्यन्ते। तत्र केषाञ्चन नामानि केवलं यथा निदानसूत्रं, ऋग्वेदप्रातिशाख्यं, ऋक्सर्वानुक्रमणी छन्दःशास्त्रम्, उपनिदानसूत्रम्, अग्निपुराणं, नाट्यशास्त्रं, स्वयंभुच्छन्दः, गाथालक्षणं, बृहत्संहितावृत्तिः, वृत्तजातिसमुच्चयः, छन्दशेखरः, रत्नमञ्जूषा, वृत्तरत्नाकरवृत्तिः सुकविहृदयनन्दिनी कृता, कविदर्पणम्, अजितशान्तिस्तवटीका, प्राकृतपैङ्गलं, छन्दोकोशः, वाणीभूषणं, वृत्तरत्नाकरटीका रामचन्द्रविबुधकृता, वृत्तरत्नाकरटीका समयसुन्दरकृता, वृत्तरत्नाकरसेतुः, वृत्तरत्नाकरभावार्थदीपिका, छन्दः कौस्तुभं, वाग्वल्लभः, वाग्वल्लभवरवर्णिनी, छन्दसन्दोहः, छन्दस्समीक्षा पंडित मधुसूदन ओझा विरचितः। एवं अन्येपि केचन छन्दोग्रन्थाः उपलभ्यन्ते। एतेषु नैके ग्रन्थाः अद्यत्वे अन्तर्जालस्थलेपि उपलब्धाः सन्ति। इदानीं छन्दोविषयकं किञ्चित् छात्रोपयोगि सामान्यज्ञानं। छन्दोभेदाः के इत्युच्यते चेत् पिङ्गलादिभिः छन्दःशास्त्राचार्यैः प्रतिपादिकं लौकिकं छन्दः द्विधा भवति। एकं तु वर्णच्छन्दः वृत्तं वा, अपरं मात्रिकच्छन्दः जातिर्वा। यथोच्यते पद्यं चतुष्पदी तच्च वृत्तं जातिरिति द्विधा। यानी पद्य जो होता है उसके 4 पाद होते हैं पद्य में, और वह पद्य 2 प्रकार का हो सकता है, या तो वह वृत्त होगा या वह जाति होगी। पाद इत्यस्य चर्चा यदि आयाति तर्हि कः पादः अस्मिन् विषये तत्र लक्षणं मिलति। ज्ञेयः पादश्चतुर्थांशः, अर्थात् श्लोकस्य चतुर्थो भागः पादः इति उच्यते। अङ्घ्रिचरणप्रभृतयः शब्दाः अपि पादस्य पर्यायत्वेन प्रयुज्यन्ते। तर्हि एतेषु द्विविधेषु छन्दस्सु वर्णच्छन्दः कः इति प्रश्नश्चेत् तत्र लिख्यते वृत्तमक्षरसङ्ख्यातम्, अर्थात् यच्छन्दः वर्णगणना परिमितं भवति तत् वर्णच्छन्दः वृत्तं वा कथ्यते। अत्र पादेषु वर्णानाम् इत्युक्ते अक्षराणाम् एव गणना भवति। यथोक्तं वृत्तमञ्जर्यामपि अक्षरैर्गणना यत्र तद्वृत्तमिति कथ्यते। उदाहरणं यथा इन्द्रवज्रवंशस्थ, मालिनी, शार्दूलविक्रीडितं, स्रग्धरा इत्यादीनि। मात्रिकच्छन्दः पुनः कः किं? जातिर्मात्राकृता भवेत्। जातिः मात्रागणना परिमिता भवति, अर्थात् मात्रिकच्छन्दः जातिः वा सा उच्यते यत्र पादेषु मात्राणां गणना भवति। वृत्तमञ्जर्याम् अपि उक्तं मात्राभिः गणना यत्र सा जातिरभिधीयते। अत्रोदाहरणानि सन्ति आर्या, दोहा, हरिगीतिका इत्यादीनि। वृत्तभेदः। वृत्तं त्रिविधं भवति। समम्, अर्धसमं वृत्तं, विषमं चेति तत्त्रिधा। समवृत्तं यस्य चतुर्षु चरणेषु अक्षरसङ्ख्या समानं भवति तत् समवृत्तं भवति, यथा अनुष्टुप्, इन्द्रवज्रादीनि। अर्धसमवृत्तं यत्र प्रथमचरणस्य अक्षरसङ्ख्या तृतीयचरणेन समानं स्यात्, द्वितीयचरणस्य चाक्षरसङ्ख्या चतुर्थचरणेन समानं स्यात्, तत् अर्धसमवृत्तम् उच्यते, यथा वियोगिनी, पुष्पिताग्रादीनि।
विषमवृत्तं यत्र चतुर्षु एव चरणेषु अक्षरसंख्या असमानं भवति तद् विषमवृत्तं भवति, यथा उद्गतादीनि। इदानीं वर्णः अथवा अक्षरं किं? वृणोति वाङ्मयम् इति वर्णः, स न क्षरतीति अक्षरमपि उच्यते। एकस्मिन्नेव काले अथवा एकस्मिन्नेव स्वराघाते यस्य ध्वनेः उच्चारणं भवति सः ध्वनिः छन्दशास्त्रे अक्षरमुच्यते। एकेन एकाधिकेन वा व्यञ्जनेन सहितः रहितः वा स्वरवर्णः अक्षरं कथ्यते। यथा इन्द्र इत्यत्र अक्षरद्वयमस्ति, इ च इन्द्र च। आङ्ग्लभाषायाम् अक्षरस्य कृते सिलेबल् शब्दः व्यवह्रियते। अक्षरस्य वर्णस्य वा कोटिद्वयं, गुरुः लघुश्च। मात्रा, वर्णोच्चारणस्य कालो मात्रा, ह्रस्वपरिमाणा च सा। वर्णस्य उच्चारणकालः मात्रा कथ्यते। ह्रस्ववर्णस्य उच्चारणे यः कालो गृह्यते स एव परिमाणो यस्याः सा मात्रा भवति। उक्तं च एकमात्रो भवेद् ह्रस्वो द्विमात्रो दीर्घ उच्यते, त्रिमात्रिको प्लुतो ज्ञेयो व्यञ्जनं चार्धमात्रिकम् इति। ह्रस्वस्य उच्चारणकालः एकमात्रा परिमितः, दीर्घवर्णस्य उच्चारणकालः मात्राद्वयपरिमितः, प्लुतवर्णस्य च मात्रात्रयपरिमितः भवति। व्यञ्जनस्य उच्चारणकालः अर्धमात्रापरिमितः भवति। लघुः, ह्रस्वो वर्णः लघुः कथ्यते यस्य एका मात्रा भवति। अ, इ, उ, ऋ, लृ एते पञ्च ह्रस्वस्वराः सन्ति। एतैः युक्तानि व्यञ्जनान्यपि तथैव। छन्दश्शास्त्रे लघुवर्णस्य कृते ल इति संक्षिप्तनामस्ति। लघुः चिह्नं सरलरेखासदृशं, आङ्ग्लभाषायाम् अल्फाबेटिक् लेटर् I यथा भवति तथैव। गुरुः, दीर्घो वर्णः गुरुः कथ्यते। आ, इ, उ, ऋ, ए, ऐ, ओ, औ एते सर्वे दीर्घस्वराः गुरुवर्णाः सन्ति। क्वचित्तु विशेषदशायां ह्रस्वोऽपि गुरुतां याति। यथोक्तं सानुस्वारश्च दीर्घश्च विसर्गी च गुरुर्भवेत्, वर्णः संयोगपूर्वश्च तथा पादान्तगोऽपि वा। सानुस्वारः अर्थात् अनुस्वारयुक्तः ह्रस्वोऽपि वर्णः गुरुर्भवति। यथा हरिं वन्दे इत्यत्र रिम् इति ह्रस्वोऽपि गुरुः। दीर्घः का, की, के इत्यादयः दीर्घाः स्वराः गुरवः भवन्ति एव। विसर्गी, विसर्गयुक्तः ह्रस्वः वर्णः गुरुः भवति। यथा हरिः इत्यत्र हकारोत्तरं यद् रिः अक्षरमस्ति तद् विसर्गयुक्तत्वाद् गुरुः जायते। संयोगपूर्वः, संयोगात् पूर्वः ह्रस्वोऽपि वर्णः गुरुः भवति। यथा विक्रमशब्दे क्र इत्यस्य हलोऽनन्तराः संयोगः इत्यनेन संयोगसंज्ञा अस्ति, अतस्तत्पूर्वः विवर्णः गुरुर्भवति। पादान्तगः वा, पादस्य अन्ते स्थितम् अक्षरं विकल्पेन लघुः अथवा गुरुः भवति। क्वचित् लघुरपि गुरुः मन्यते, क्वचिच्च गुरुरपि लघुः मन्यते। गुरोः संक्षिप्तनाम गु इत्यस्ति। अस्य चिह्नम् अवग्रहवत् भवति। यथा आङ्ग्लभाषायां रोमन् अल्फाबेटिक् लेटर् एस् भवति खलु, तथैव। गणः, वर्णानां मात्राणाञ्च गणनसौविध्यार्थं गणः कल्पितः। वर्णच्छन्दस्सु वर्णानां गणनायै वर्णात्मकगणाः प्रयुज्यन्ते। मात्रिकच्छन्दस्सु च मात्राणां गणनायै मात्रात्मकगणाः प्रकल्पिताः सन्ति। गणेषु
लघुगुरुवर्णानां क्रमो निश्चीयते। वर्णात्मको गणः। वर्णवृत्तानां लक्षणानि परिज्ञातुं वर्णात्मकगणानां परिचयः आवश्यकः। वर्णत्रयसमूहात्मकः वर्णात्मको गणो भवति। गुरुलघुवर्णत्रिकं विविधेन क्रमेण लिखामश्चेद् गणितस्य पद्धत्या तस्य त्रिकस्य 8 भेदाः जायन्ते। अतः वर्णात्मकगणाः 8 सन्ति। ते च यगण मगण तगण रगण जगण भगण नगण सगणाः। एतेषां गणानां स्वरूपं यथा मस्त्रिगुरुस्त्रिलघुश्च नकारो भादिगुरुः पुनरादिलघुर्यः जो गुरुमध्यगतो रलमध्यः सोऽन्तगुरुः कथितोऽन्तलघुस्तः। अर्थात मगणः त्रिगुरुः भवति, गुरुः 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 इति। नगणः त्रिलघुः भवति, लघुः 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 इति। भगणः आदिगुरुः भवति, गुरुः लघुः लघुः इति। यगणः भवति आदिलघुः, लघुः गुरुः गुरुः इति। जगणः भवति गुरुमध्यगतः, लघुः गुरुः लघुः इत्येवम्। रगणः लमध्यः भवति, अर्थात गुरुः लघुः गुरुः इति। सगणः भवति अन्तगुरुः, लघुः लघुः गुरुः इत्येवम्। तगणः भवति अन्तलघुः, गुरुः गुरुः लघुः इत्येवम्। प्रकारान्तरेण एतद् एवमप्युच्यते। आदिमध्यावसानेषु भजसा यान्ति गौरवं यरता लाघवं यान्ति मनौतु गुरुलाघवम्। वस्तुतः गणनाम गणस्वरूपं च परिज्ञातुं स्मर्तुं च सरलोपायः वर्तते एतल्लघुसूत्रं यमाता राजभानसलगाः इति। अत्र आदौ अष्टाक्षराणि गणसूचकानि, नवमाक्षरं लघोः सूचकं, दशमञ्चाक्षरं गुरोः सूचकमस्ति। अत्र यस्य गणस्य स्वरूपं ज्ञातव्यं तस्य नामाक्षरादारभ्य आहत्य अक्षरत्रयं स्वीकरणीयं। तदक्षरत्रयमेव तस्य गणस्य स्वरूपम् इति वयं जानीम एव। यथा तगणस्य स्वरूपं ज्ञातुं सूत्रे तकारादारभ्य अक्षरत्रयमस्ति ताराज इति। अस्य यत् गुरुः गुरुः लघुः स्वरूपमस्ति तदेव तगणस्य स्वरूपमस्ति। एतत् सूत्रं जिह्वाग्रं कृत्वा अस्य उपयोगं कुर्वन् सर्वेषां वर्णात्मकगणानां स्वरूपं ज्ञायते। मात्रात्मको गणः। मात्रिकच्छन्दसाम् उपकारकः मात्रिको गणः भवति। मात्राचतुष्टयसमूहात्मकः मात्रिको गणो भवति। 5 एव मात्रात्मकगणाः भवन्ति, यतो हि गुरुं लघुं च स्वीकृत्य चतस्रिणां मात्राणां समूहः अर्थात् गणः निर्मीयते चेत् सः 5विधः एव भवति। यथा प्रथमः सर्वगुरुः, गुरुः गुरुः एवं चतस्रः मात्राः। द्वितीयः अन्तगुरुः अर्थात् लघुः लघुः गुरुः, आहत्य चतस्रः मात्राः। तृतीयः मध्यगुरुः अर्थात् लघुः गुरुः लघुः, आहत्य चतस्रः मात्राः। चतुर्थः आदिगुरुः अर्थात् गुरुः लघुः लघुः, अत्रापि आहत्य चतस्रः मात्राः। पंचमश्च सर्वलघुः अर्थात् लघुः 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 लघुः, अत्रापि आहत्य चतस्रः मात्राः। इदानीं यतिः किमिति? यतेर्लक्षणं क्रियते। यतिर्जिह्वेष्टविश्रामस्थानं कविभिरुच्यते। सा विच्छेदविरामाद्यैः पदैर्वाच्या निजेच्छया। छन्दसः उच्चारणे नियतस्थानेषु विरामो यतिः कथ्यते। विच्छेद विरतिः विरामादीनि अस्या एव नामानि सन्ति।
यतिविषये सामान्यो नियमो यथा यतिः सर्वत्र पादान्ते श्लोकार्धे तु विशेषतः, अर्थात प्रत्येकस्य चरणस्यान्ते सर्वदा यतिर्भवति, श्लोकस्यार्धे अर्थात द्वितीयपादस्यान्ते तु विशेषेण यतिः आवश्यकी, अन्यत्र तु छन्दोलक्षणे यथा निर्देशं यतिः कार्या। यतिरपि छन्दोगाने माधुर्यकारणमस्ति। छन्दोलक्षणेषु तृतीयान्तः संख्याबोधकः पदः यतिनिर्देशः क्रियते। संख्याबोधक सांकेतिकशब्दाः केचन। छन्दोलक्षणेषु प्रायः संख्याबोधनार्थं सांकेतिकशब्दाः प्रयुज्यन्ते, यथा रसाः षड् भवन्ति, अतः षड् संख्यां बोधयितुं रसशब्दस्य प्रयोगः क्रियते। एषा संस्कृतस्य पद्धतिरस्ति। एतादृशाः केचन संकेतशब्दाः सन्ति, यथा एकम् इत्यस्य कृते चन्द्रमा पृथ्वी, द्वे इत्यस्य कृते पक्षः नेत्रम् इति, त्रयम् इत्यस्य कृते गुणाः रामः अग्निः इत्येवं, चत्वारि इत्यस्य कृते वेदः वर्णः युगः आश्रमः इत्यादयः शब्दाः, पंच इत्यस्य कृते शरः इंद्रियं भूतं तत्वं, षड् इत्यस्य कृते शास्त्रं रसः ऋतुः, सप्त इत्यस्य कृते अश्वः मुनिः लोकः स्वरः, अष्ट इत्येतदर्थं वसुः याम सिद्धिः भोगी, नव इत्यस्य कृते अंकः ग्रहः द्रव्यं निधिः, दश इत्यस्य कृते दिक् अवतारः इत्येवम्, एकादश इत्यस्य कृते रुद्रः, द्वादश इत्यस्य कृते सूर्यः भासः इत्येवमादिकम्। इदानीं छन्दोज्ञानस्य का आवश्यकता इत्यस्मिन् विषये किञ्चित् चर्चां कुर्मः। भाषापरिचयानन्तरं काव्यानाम् अध्ययनार्थं छन्दोज्ञानम् आवश्यकं भवति। इतरभाषासाहित्यमधिगन्तुं छन्दसां पूर्वज्ञानम् आवश्यकं नैव भवतु नाम, किन्तु सामान्यछन्दोज्ञानमन्तरेण संस्कृतसाहित्याधिगमो न भवति, तस्य पद्यबहुलत्वात्। छन्दोज्ञानमन्तरेण संस्कृते काव्यसर्जनं तु खपुष्पायितमेव। गुरुं लघुं यतिस्थानादिकञ्च ज्ञात्वैव कस्यापि पद्यस्य सम्यगुच्चारणं कर्तुं शक्यते। प्रादेशिकभाषाणां छन्दोज्ञानार्थमपि संस्कृतछन्दोज्ञानमावश्यकमस्ति, यतो हि तासामपि भाषाणां छन्दःशास्त्रं संस्कृतछन्दःशास्त्रमूलकम् एवास्ति। छन्दसां गेयता हृदयस्थकोमलभावानाम् अभिव्यक्तेः नैसर्गिकमाध्यमं छन्द एवास्ति। अन्तःस्थलस्य मर्मस्पर्शिनो भावस्य अभिव्यक्तिकरणाय कवयः छन्दसामेवाश्रयं स्वीकुर्वन्ति। छन्दयति आह्लादयति इत्यतः छन्द उच्यते। आह्लादकत्वञ्च छन्दसां गेयताश्रितं। यथा खलु अभिनेयता नाट्यानां कश्चित् धर्मो विशेषस्तथैव छन्दसां धर्मः गेयता अस्ति। गद्यानुमिश्रितपद्यसूक्तिः हृद्या हि वाद्यकलया कलितेव गीतिः इति वचनानुसारं गेयबन्धो बन्धान्तरमतिशेते। रागसंयोगो हि गेयतापादको भवति, अतः पद्यकाव्यनिर्माणप्रवृत्तिराधिक्येन सम्भवति। गद्येऽपि पद्यबन्धोऽवलम्ब्यते कविभिः। रूपकेषु पद्यरचनायाः इदमेव गेयत्वं कारणम्। प्रयुक्तछन्दसोऽपि गेयताविरहे हतवृत्तत्वाख्यः काव्यदोषः परिगण्यते। तस्माद् गेयताप्रयोजनकेऽपि छन्दसि गेयत्वम् अनिवार्यम् इत्याशयः। काव्यानुभूतिः वस्तुतः गानाधीना अपि गानप्रयोजिकापि भवति।
अतः संस्कृते छन्दसां गानं वैदिककालतः प्रचलदस्ति। इदानीन्तने काले तत्र किञ्चिदिव शैथिल्यं दरीदृश्यते। गानपरम्परा क्षीयमाणावलोक्यते। पठकाः पाठकाश्चापि छन्दोगानपद्धतिं विस्मृतवन्तः। शिक्षकाणाम् अस्माकं कर्तव्यमिदमस्ति यत् प्रथमतो विज्ञेभ्यः केभ्यश्चित् स्वयमधीत्य ततो संस्कृतशिक्षणकाले कक्षासु तस्य प्रयोगः विधातव्यः, येन एषा छन्दोगानपरम्परा लुप्ता न स्यात्। आगामिसत्रेषु एकैकं छन्दः स्वीकृत्य तल्लक्षणादिपुरस्सरं सस्वरपाठं प्रस्तोतुम् अहं यतिष्ये। ओमिति।